इत्येव पश्यामः। स्पृशो नरके क्विन् इति अनन्तरसूत्रमस्ति। स्पृशो नरके क्विन्, स्पृशः अनुदके क्विन्। स्पृशः स्पृशधातोः स्पृशः संस्पर्शने इति अस्ति धातुः। अस्मात् धातोः क्विन् इति प्रत्ययो भवति। क्विन् इति प्रत्ययः। वस्तुतः इदं सूत्रं कौमुदीरीत्या पूर्वं प्रथमे भागे एव व्याख्यातं, परन्तु अष्टाध्यायीस्थक्रममाश्रित्य पुनः अत्र कौमुदीसप्ततिः उच्यते। व्याख्यातं तु पूर्वमेव, उदाहरणं च नाम तत्रैव उक्तं, परन्तु इदानीं पूर्वकृतप्रकरणे अष्टाध्यायीस्थद्वितीयपादस्थसूत्राणि तेषाम् उदाहरणानि च प्रदर्श्यन्ते इति कृत्वा तं क्रमं पुरस्कृत्य पुनः इदं सूत्रम् अत्र एकवारं स्मारितम्। स्पृशधातोः क्विन् प्रत्ययः भवति अनुदके। अनुदके इति सप्तम्यन्तं, तेन उदक नाम न उदकम् अनुदकं तस्मिन् अनुदके इति विग्रहः। अनुदके इति सप्तम्यन्तम् इति कृत्वा धात्रोपदं सप्तमीष्ठम् इत्यनेन उपपदम् इति लक्ष्यते। तेन उदकभिन्ने उपपदे पदे, उदकभिन्ने उपपदे सति स्पृशधातोः क्विन् इति प्रत्ययो भवति इति सूत्रार्थः। सामान्यतया एवं वदामः, पुनः अत्र महान् विचारः अस्ति, अग्रे सः विचारः करिष्यते। इदानीम् अत्र प्रकरणे कर्मणि इति अस्ति, सुपि इति अपि अस्ति। इदानीं नाम सुपिस्थः इति सूत्रात् सुपि इति वर्तते, एवं कर्मण्यन् इति सूत्रात् कर्मणि इति च वर्तते। इदानीम् अत्र कस्य अन्वयः भवति? एवमेव पूर्वसूत्रे कर्तरि भव खिष्णुच् खुकन्यो इति सूत्रं वयं दृष्टवन्तः। तत्र कर्तरि इति पदस्य अपेक्षा नास्ति, तस्मिन् सूत्रे नास्ति, उत्तरसूत्रे तस्य अपेक्षा अस्ति इति तं विचारं कृतवन्तः। इदानीं तस्यापि अनुवृत्तिः भवति। एवमेव कर्तरिकृत् इति सूत्रम् उत्सर्गसूत्रमस्ति, तदपि अस्ति। एवञ्च क्विन् प्रत्ययः कर्तरि भवति। अनुदके सुबन्ते उपपदे कर्मणि इति इदानीम् आपाततः योजयामः। अनुदके उदकभिन्ने कर्मणि सुबन्ते उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति कर्तरि, कर्तृत्वे इति सूत्रार्थः इदानीं लब्धः। इदानीं विचारः, अत्र कर्मणि इति स्वीकर्तव्यं वा सुपि इति स्वीकर्तव्यं वा, कर्तरि इति पुनः कर्तरिकृत् इत्यत्र अस्ति एव खलु, पुनः पूर्वसूत्रात् पुनः कर्तरि इति किमर्थम् अत्र अनुवर्तनीयम् इत्यादि विचाराः अत्र सन्ति। अत्र मतभेदः अस्ति। कर्तरि इत्यस्य अनुवृत्तिः अस्ति, तेन नाम अनुवृत्तिसत्त्वात् सूत्रार्थः किञ्चित् विलक्षणः भवति। अनुवृत्तिः नास्ति तर्हि तथापि सूत्रार्थः किञ्चित् विलक्षणः भवति इत्यादिकम् अत्र मतभेदरीत्या अस्ति। इदानीं प्रथमं वयम् अनुवृत्तिं स्वीकृत्य पश्यामः। कर्तृर्थे स्पृशधातोः क्विन् प्रत्ययः भवति इत्यस्ति, पुनः कर्तरि इत्यनुवृत्तं। कर्तरि इति उत्सर्गतया लभ्यमाने सति पुनः कर्तरि इति अस्ति कृत्वा तदनुवृत्तिसामर्थ्यात् अत्र कर्तृप्रत्ययत्वं स्वीक्रियते। प्रत्ययत्वं नाम आधिक्यम् इत्यर्थः। समूहः, आधिक्यं। प्रत्ययपदस्य बहवः अर्थाः सन्ति। प्रत्ययपदस्य उदात्तस्वरः इत्यपि अर्थः अस्ति, अन्यत्र नाम उच्यते। इदानीं कर्तरि इति पदे अनुवर्तमाने पुनः कर्तरि इत्यस्य अत्र ग्रहणं प्रत्ययार्थं नाम अर्धाधिक्यबोधनार्थम् अथवा समूहार्थबोधनार्थम् इति स्वीक्रियते अत्र। तेन किं लभ्यते इत्युक्ते, यत्र कर्तृसमूहः भासते तत्र स्पृशधातोः क्विन् प्रत्ययः भवति इति सूत्रार्थः। इदानीं कर्तृसमूहः कुत्र भासते?
इति प्रश्नः। कर्तृसमूहः भासते कुत्र इत्युक्ते कर्मणि इत्यनुवृत्तौ कर्मणि इति अननुवृत्तौ च भासते। यदि कर्मणि इति अनुवर्तते पूर्वसूत्रात् तदा कर्मणि उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति कर्तृर्थे। इदानीं कर्मणि इति नानुवृत्तं तदा सुबन्ते सामान्यतया सुबन्ते उपपदे सर्वस्मिंश्च सुबन्ते उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति कर्तृर्थे। इदानीं कर्तृ भेदः उभयत्रापि अस्ति। कथमस्ति उदाहरणं पश्यामः। घृतं स्पृशति इत्यत्र घृतरूपकर्म अत्र उपपदत्वे नास्ति। घृतरूपकर्मनिपदे स्पृशधातोः क्विन् प्रत्ययः। एवमेव मन्त्रेण स्पृशति। मन्त्रेण इति सुबन्तम्। अत्र सुबन्तम् इत्युक्ते कर्मभिन्नसुबन्तम्। कर्मभिन्नसुबन्तम् इति कृत्वा मन्त्रेण स्पृशति इत्यत्र अन्यः कर्ता अत्र कर्तृत्वभेदः अस्ति। नाम घृतं स्पृशति इत्यत्र यादृशं कर्तृत्वं तादृशं कर्तृत्वं मन्त्रेण स्पृशति इत्यत्र नास्ति। कर्तृत्वभेदः अस्ति। कर्तृत्वभेदः अस्ति इति कृत्वा घृतं स्पृशति इत्यत्र एकविधं कर्तृत्वं मन्त्रेण स्पृशति इत्यत्र अन्यादृशं कर्तृत्वम् एवञ्च अत्र कर्तृत्वसमूहः कर्तृप्रत्ययः सिद्धः एवञ्च कर्तृप्रत्ययः अत्र अस्ति इति कृत्वा उभयत्रापि अयं क्विन् प्रत्ययः भविष्यति। तेन मन्त्रेण स्पृशति इत्यर्थेपि क्विन् प्रत्ययः भवति। घृतं स्पृशति इत्यत्रापि क्विन् प्रत्ययः भवति। अयमर्थः कथम् आनीतः इत्युक्ते कर्तरि इति अनुवृत्त्या आनीतः। यदि कर्तरि इति नास्ति तदा केवलं नाम घृतं स्पृशति इत्यत्रैव क्विन् प्रत्ययः भवेत्। मन्त्रेण स्पृशति इत्यत्र क्विन् प्रत्ययः न स्यात्। अतः मन्त्रेण स्पृशति इत्यत्रापि क्विन् प्रत्ययसाधनाय पूर्वसूत्रात् कर्तरि इति आनीतम् अनुवर्तते इति वक्तव्यम् उक्तं च। इदं सर्वं काशिकाकर्तृभिः स्वपङ्क्तिभिः उच्यते। कथम् इदानीं काशिका दृश्यते कौमुदीं किञ्चित् अग्रे पश्यामः। इदानीं काशिकां पश्यामः वयं। स्पृशोऽन्तके क्विन् स्पृशधातोः अनुदके सुबन्ते उपपदे क्विन् प्रत्ययो भवति। अयं सूत्रार्थः। ननु च सकर्मकत्वात् स्पृशेः कर्मोपपदं प्राप्नोति। स्पृशधातुः सकर्मकः स्पृशति इति श्रवणानन्तरमेव किं स्पृशति इति कर्मणः आकाङ्क्षा अवश्यं वर्तते। अतः अयं धातुः सकर्मकधातुः भवति। एवञ्च कर्मणि उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति इति वक्तव्यं खलु। तथा अनुक्त्वा सुबन्ते उपपदे इति किमर्थम् उक्तम् इति प्रश्नः। नैष दोषः। कर्तरि इति पूर्वसूत्रात् अनुवर्तते। कर्तरिः कृष्णस्कुकण्यो इत्यस्मात् कर्तरि इति अनुवर्तते। कर्तरि कृत् इति अस्ति एव। अतः कर्तृद्वयं लब्धं। तदेव अग्रे उच्यते। एतदुभयं कर्तृद्वयं किं कथयति इत्युक्ते तत् कर्तृप्रत्ययार्थं विज्ञास्यते। नाम कर्तरिकृत् इति सूत्रेण कर्तृर्थे क्विन् प्रत्ययः भवति इत्यर्थे लब्धे पुनः कर्तरि इति अत्र उक्तत्वात् अत्र कर्तरि इति पदं कर्तृप्रत्ययं बोधयति, कर्तृसमूहं बोधयति, कर्तृभेदं बोधयति। तेन सुबन्तमात्रे च उपपदे सुबन्तमात्रे उपपदे कर्तृप्रत्ययो लभ्यते। कर्तृप्रत्ययः कदा लभ्यते इत्युक्ते केवलं कर्मणि उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति इत्युच्यते तर्हि कर्तृभेदः न लभ्यते, कर्तृप्रत्ययः न लभ्यते इति कृत्वा सुबन्ते उपपदे इति स्वीकर्तव्यं। यदा सुबन्ते उपपदे इति स्वीकुर्मः तदा कर्तृभेदः लभ्यते। सुबन्तमात्रे च उपपदे कर्तृप्रत्ययो लभ्यते। घृतं स्पृशति घृतं स्पृशति इत्यर्थे कर्मणि सुबन्ते उपपदे उदाहरणं मन्त्रेण स्पृशति मन्त्रस्पृक्। अत्र नाम सुबन्ते सामान्यतया सुबन्ते उपपदे क्विन् प्रत्ययः भवति इत्यस्य उदाहरणं। जलेन स्पृशति जलस्पृक्।
घृतं स्पृशति इत्यत्र कर्म अस्ति मन्त्रेण जल स्पृशति जलेन स्पृशति इत्यत्र मन्त्रः वा जलं वा कारणं सम्पद्यते कारणमेव मन्त्ररूप कारणद्वारा जलं स्पृशति तत्रापि केवल जलस्पर्शः नास्ति मंत्र उच्चारण रूपकरणद्वारा जलं स्पृशति तदा एव तस्य पावनत्वं लभ्यते केवलं जलस्पर्शनेन तस्य पावनत्वं न लभ्यते मन्त्रोच्चारणपूर्वक जलस्पर्शनेन पावनत्वं लभ्यते इति कृत्वा मंत्र उच्चारणम् अत्र कारणं भवति एवञ्च करणे उपपदेपि अयं किञ्चित् भवति जलेन स्पृशति अन्यत् पदार्थान्तः जलम् अत्यन्तं पवित्रमिति अस्माकं किं चिन्तनं न शास्त्रेषु एवं सिद्धान्तितम् आपः पवित्रं प्रथमं पृथिव्याम् इत्यादिकं विचार्यते जलम् अत्यन्तं पवित्रमिति कृत्वा यदि अशुचि पदार्थस्पर्शः कर्तव्यः भवति तर्हि जलेन कर्तव्यः इति उच्यते जलेन कर्तव्यः इत्युक्ते जलस्य धारापातनं नापेक्षितं जलेन स्पर्शः कर्तव्यः इत्येव जलस्य धारापातं कृत्वा जलव्यर्थीकरणं जलस्य भवतु इति प्राचीनानाम् आशयः न स्यात् वयं प्रकारान्तरेषु गच्छामः इदानीं जलेन पदार्थान्तरं स्पृशति इत्यत्र तदेव अलवाटु इति किञ्चित् लघुभूतं पदं तदेव इदानीम् अत्र जलेन इति जलेन स्पृशति इत्यत्र जलमपि कारणं जलरूपकरणद्वारा पदार्थान्तरं स्पृशति तेन अशुचिनिवृत्तिः भवतु इति धिया इदानीम् अत्रापि जलेन स्पृशति इत्यत्रापि अयं बिम्बच्छेदः भवति तेन जलस्फुट् इति रूपं सिद्ध्यति अत्र प्रक्रिया नोच्यते यतः प्रक्रिया कथनं तावत् जलेन स्पृशति अथवा घृतं स्पृशति इत्यर्थे जलरूपकरणे उपपदे स्पृशधातुः प्विन् सर्वलोपि प्रत्ययः तेन जलस्पृश् इति नाम क्रियन्तं प्रातिपदिकं लभ्यते अत्र महती प्रक्रिया अस्ति तत्र प्रक्रियायां वयम् इदानीम् अत्र विशामः यदि प्रविश्यते तर्हि पुनः अस्माभिः शब्दाधिकारप्रक्रिया द्रष्टव्या इति कृत्वा तत्र प्रवेशः इदानीं न क्रियते नाम घृतं स्पृशति इत्यर्थे वा मन्त्रेण स्पृशति जलेन स्पृशति इत्यर्थे वा घृतस्पृश् एवं मन्त्रस्पृश् जलस्पृश् इति शकारान्त प्रातिपदिकम् अत्र लभ्यते अत्र महती प्रक्रिया अस्ति अन्ततो गत्वा घृतस्पृक् मन्त्रस्पृक् जलस्पृक् इति रूपाणि बहूनि रूपाणि अत्र एका रीतिः प्रदर्शिता अत्र रूपेषु भेदः अस्ति शब्दाधिकारे सः भेदः द्रष्टव्यः इदानीं तत्र न प्रविश्यते सर्वात्मना एवं सर्वात्मभेदः अस्ति कृत्वा तत्र अस्माभिः न गम्यते एवं घृतं स्पृशति घृतस्पृक् मन्त्रेण स्पृशति मन्त्रस्पृक् जलेन स्पृशति जलस्पृक् इति उदाहरणानि अत्र काष्ठायमुक्तानि अनन्तरं दलवार्तिकी प्रदर्श्यते మేఘకృతు వస్తుందా మేఘకృతు మేఘాన్ని ధరించింది అదేంటి మీకు ఇప్పుడు అదే మరి మేఘం స్పృశిస్తుంది కదా మేఘేన స్పృశతి అనే మేఘేన స్పృశతి మేఘస్పృక్కు అవ్వచ్చు మేఘేన స్పృశతి కః స్పృశతి కిం స్పృశతి జలం మేఘంతో మేఘాన్ని స్పృశిస్తుందా మేఘమే జలాన్ని స్పృశిస్తుంది కర్మణ ప్రయోగం కర్మణ ప్రయోగం దగ్గర మనకి ప్రత్యయం కాదు సరే అప్పుడు మాకు అన్య ఆశంక పనికిమాల ఆశంక पनिकिमालिनेषु वयं वाता एवं दुःखं प्राप्नुमः अहं किमपि किञ्चित् कठिनं उक्तवान् स्यात् न ज्ञायते अनुदके इति किम् उदकस्पर्शः ఉదకస్పర్శ అదే మేఘస్పర్శ అన్నాను మేఘస్పర్శం కాదు తల్లి అనుద సూత్రంలో
సూత్రం అదే. అనుదక్కే క్విన్ అని ఉంది. ఉదకం అనేది ఉపపదంగా ఉన్నప్పుడు క్విన్ ప్రత్యయం రాదు అని అక్కడ అర్థం. ఉదకం నీరుగా జలం అన్నాను అంతే. అవును తల్లి, జలస్పృక్ అందుకే చూసాం. ఉదకం అనే దాన్ని నిషేధం చెప్పారు కాబట్టి ఉదక అర్థాన్ని చెప్పలేదు కాబట్టి జలస్పృక్ అని ఉదాహరణ అయ్యింది. లేదంటే ఉదక స్పర్శ అంటే జలస్పర్శ అని అయి ఉండాలి. అందుకే ఏదీ ప్రసంగవశాత్ ఆగతం. ఉదకస్పృక్ ఇది నభవతి, ఉదకస్పర్శः इति भवति, जलस्पृक् इति भवति. जलेन स्पृशति, जलेन स्पृशति इत्यत्र जलम् उपदत्ते नास्ति, परन्तु अत्र अनुदके इति निषेधः नास्ति. अतः उदक शब्दान् पूर्व्यभावात् उदक इति शब्दः तत्र नास्ति. जलेन स्पृशति इति उदक अर्थः अस्ति चेदपि शब्दः नास्ति इति कृत्वा तत्र निषेधो नास्ति. जलस्पृक् इति रूपं सिद्धं. यदा उदक इति शब्दानुपूर्वी उपपदत्वेन भवति तत्र अयं क्विन् प्रत्ययः न भवति. अतः उदकं स्पृशति इत्यर्थे उदकस्पर्शः इत्येव भवति. कर्मण्यम् इत्यनेन अण् प्रत्ययः भवति. ओ जलं नास्ति, उदकमेव. उदकमेव मुख्यं. जलं उदकशब्दस्वरूपमेव अదే उदकशब्दस्वरूपं यत्र भवति तत्र क्विन् प्रत्ययः न भवति. यत्र उदकशब्दस्वरूपं नास्ति तत्रैव क्विन् प्रत्ययः. अतः उदकस्पर्शः इत्येव भवति. अनन्तरम् अत्र प्रत्ययस्वरूपे विचारः. नकारः क्विन् प्रत्ययस्य कुः इति विशेषणार्थः. अस्मिन् सूत्रे क्विन् इति प्रत्ययस्वरूपम् आचार्यैः सूचितमस्ति. तत्र क्विन् इत्यत्र नकारः मास्तु. क्विन् प्रत्ययस्य स्पृशोऽनुदके क्विः इत्येव सूत्रं भवतु इति आशङ्का. यदि क्विः इति प्रत्ययः उच्यते तदा क्विन् प्रत्ययस्य कुः इत्यत्र क्लेशः भवति. तत्र क्विन् प्रत्ययः इति उक्तम् इति कृत्वा अत्र क्वि इति उच्यते तर्हि तत्र प्रत्ययः नाम पुनः तत्र परिष्कार्यः भवति. तत्र काशिकामूले एवमस्ति. अन्य अग्रिमकोटिः सा एव. यदि इदानीं क्विन् प्रत्ययस्य कुः इति सूत्रे भेदः अस्ति भविष्यति इति चेत् तत्रापि क्विन् प्रत्ययस्य कुः इत्येव सूत्रम् उच्यताम्. अत्र नकारः यदि नास्ति क्विन् प्रत्ययस्य कुः इत्यत्रापि नकारः मास्तु. स्पृशोऽनुदके क्विन् इत्यत्र नकारः अस्ति इति कृत्वा क्विन् प्रत्ययस्य कुः इत्यत्र नकारः अपेक्षितः इति भवद्भिः उक्तम्. अत्रैव नकारः मास्तु, तत्रापि नकारः मास्तु, उभयत्रापि नकारः मास्तु. तत्रापि क्विन् प्रत्ययस्य कुः इत्येव उच्यताम्. यदि क्विन् प्रत्ययस्य कुः इत्युच्यते तदा क्विनः क्विपः एवं यत्र यत्र क्विस्वरूपमस्ति तस्य सर्वस्यापि ग्रहणं भविष्यति इति पुनः आशङ्का. तस्य व्याख्यानं तस्य समाधानं किम् उक्तम् इत्युक्ते व्याख्यान्तो विशेषप्रतिपत्तिर्न हि सन्देहः दलक्षणम् इति परिभाषाद्वारा अत्र क्विन् प्रत्ययस्य कुः इत्येव सूत्रमस्तु. क्विन् इति तत्रापि नकारः मास्तु. तत्र क्विबादिः नैव गृह्यते, केवलम् अयमेव गृह्यते इति व्याख्यास्यामः. भाष्यकारैः एवम् उक्तम्. यदि अस्य स्पृशोऽनुदके क्विः इत्यस्य ग्रहणं भवति, प्रत्यान्तरस्य ग्रहणं न भवति इति यदा व्याख्यायते तदा दोषो नास्ति. अयं विचारः अत्रत्यः नास्ति. काशिकामूले वा अन्यत्र अत्र व्याख्याने नास्ति, भाष्यव्याख्याने अस्ति. एवं च कृत्वा अत्र नकारः प्रत्याख्यातः इत्युच्यते. क्विन् प्रत्ययस्य कुः इत्यत्र नकारः अत्र स्पृशोऽनुदके क्विन् इत्यत्र नकारः प्रत्याख्यातः. भाष्यसिद्धान्तः अयं. भाष्यसिद्धान्तः इत्युक्ते पुनः अग्रिमचिन्तनं तु नैव सम्भवति वक्तुम्. अयमेव सर्वात्मना भाष्यसिद्धान्तः इति वक्तुं नैव शक्नुमः. इदानीन्तनग्रन्थैश्च एतावद् व्याख्यानैः एवं ज्ञायमानः सिद्धान्तः. अग्रिमकाले अयम् नाम एकदेशी सिद्धान्तः भवितुमर्हति न ज्ञायते. नकारः नापेक्षितः, नकारः प्रत्याख्यातः इति भाष्यसिद्धान्तः. अत्र सः सिद्धान्तः काशिकाकर्तृभिः कण्ठतः नोच्यते. काशिकाकर्तृभिः किमुच्यते? नकारः किमर्थः इत्युक्ते क्विन् प्रत्ययस्य कुः इत्यत्र अस्यैव ग्रहणं यथा स्यात्, अतः
अत्र नकारः अपेक्षितः। तावता अत्र काशिकाग्रन्थः सम्पूर्णः। अन्यत्र ग्रन्थेषु पुनः अन्ये विचाराः कृताः। अत्रापि न्यासादिषुपि इमे विचाराः स्पष्टाः स्युः, अग्रे पश्यामः। एतावत्पर्यन्तं सर्वेषां स्पष्टं वा काशिका मूलस्य? अस्ति एवं एकानुबन्धग्रहणे न द्व्यनुबन्धकस्य ग्रहणं तदनुबन्धकग्रहणे न अतदनुबन्धकस्य ग्रहणम् इति परिभाषयापि तत्र वक्तुं शक्यते, अवश्यं शक्यते। इदानीम् अत्र क्वि इति इकारान्तप्रत्ययः, क्विप् इति पकारान्तप्रत्ययः, तदपि व्याख्यासु आगच्छति, तदप्यस्ति एव, एवम् उत्तमम्, अवश्यं। तदपि इदानीं व्याख्यानम् इत्युक्ते किं? व्याख्यानम् इत्युक्ते विशेषचिन्तनं। विशेषचिन्तने उपायः अयम्। विशेषचिन्तनम् इत्युक्ते तत्र किमपि उपादेयत्वेन भवितव्यं खलु। किमपि उपादेयं विना एतदेवम् अस्ति इति केनापि वक्तुं न शक्यते, केनापि नोच्यते, केनापि न वक्तव्यं च। एवम् अत्र क्विप्रत्ययस्य कुः इति सूत्रम् अस्ति चेदपि केवल अत्र उक्त क्विप्रत्ययस्य ग्रहणं भवति, न तु क्विप् प्रत्ययस्य इति व्याख्यायते। कथं व्याख्यायते, किम् आधारेण व्याख्यायते इत्युक्ते एतत् परिभाषाधारेण व्याख्यायते। अन्यथा स्वयं व्याख्यातृभिः अपि विना आलोचनं निपातवद् वक्तुं न शक्यते। निपातवद् उच्यते, परन्तु जघन्यरीत्या उच्यते, नाम कुत्सित व्याख्यानं भविष्यति। अत्र उपायान्तरं किमपि नास्ति, एतदेवमेव भवति इत्युच्यते, तर्हि जघन्यव्याख्यानम् इत्युच्यते। जघन्यव्याख्यानं नाम निन्दितकुत्सितव्याख्यानम् इत्यर्थः। एवम् సో ఒకవేళ అలా కర్తృప్రచయము అన్నది లేకుండా ఉంటే, అంటే ఇప్పుడు రెండు కర్తరులు అనుభూతుల్లో లేవు అని అన్నప్పుడు మనకి కరణము ఉపపదంగా ఉన్నప్పుడు క్వింగ్ రావడానికి అవకాశం లేదా? अस्ति तद् अग्रे पश्यामः। इदानीम् अत्र वयं काशिकारीत्या एवं पश्यामः, पुनः अत्र सूत्राध्ययने अग्रे भेदाः आगच्छन्ति। एवम् अत्रैव तस्यापि सम्बन्धः अत्रैव अस्ति। क्विन् प्रत्ययस्य कुः, क्विन् प्रत्ययस्य कुः इति सूत्रमस्ति, तर्हि तत्र क्विन् प्रत्ययस्य क्विन् प्रत्ययस्य इत्यत्र समासः कः, तत्र विग्रहवाक्यं किं भवति, तस्य कुत्र अन्वयः भवति इति व्याख्यानम् आधारीकृत्य अत्र कर्तरि इत्यपेक्षितं वा न वा, पुनः कर्तृप्रत्ययः अङ्गीकर्तव्यः न वा इति अग्रे व्याख्यानम् आगच्छति। काशिका पङ्क्तिभिः वयम् इदानीम् अनुवादं पश्यामः। पुनः अत्र अन्यत् व्याख्यानान्तराधारेण भेदः भवितुमर्हति। एवम् एतावत्पर्यन्तं सर्वेषां स्पष्टं वा? केषामपि प्रश्नः अस्ति वा? इदानीम् अत्र किञ्चित् न्यासं पश्यामः। विषोऽन्तके क्रियते सुपिस्तः इत्यत्रोक्तं कर्मणि सुपि इति द्वयम् अनुवर्तते। तत्र सकर्मकेषु कर्मणि इति उपतिष्ठते, अन्यत् सुपि इति। स्विषये सकर्मकः, अतः स्विषधातोः अन्तके सुबन्ते उपपदे इत्युक्ते पूर्वापरव्याहृति मन्यमानः ननु च इत्यादिना नैष इत्यादिना परिहारः। एतावत्पर्यन्तं नाम एका कोटिः सम्पन्ना। अत्र किमुच्यते इत्युक्ते पूर्वं काशिकाग्रन्थव्याख्याने सुपिस्थः कर्मण्यन् इत्यादि सूत्रविवरणप्रसङ्गे कश्चन विषयः प्रतिपादितः।
कः विषयः इत्युक्ते कर्मणि उपपदे धातोः प्रत्ययः भवति, सुबन्ते उपपदे धातोः प्रत्ययः भवति इति प्रकरणद्वयमस्ति। कर्मण्यन्नु सुपिस्तः इति सूत्रद्वयप्रसङ्गे वर्तते इदं प्रकरणद्वयम्। इदानीम् अनयोः व्यवस्था कथं कर्तव्या? कर्मणि उपपदे नाम प्रत्ययः कदा भवति, सुबन्ते उपपदे प्रत्ययः कदा भवति इत्युक्ते तत्र कथं व्यवस्था कर्तव्या? नाम उभयोः परस्पर भेदः अस्ति खलु इति प्रश्नः जातः। तत्र व्यवस्थापनाय इदं प्रकरणद्वयम् उक्तं। किमुक्तं? यत्र धातुः सकर्मकः भवति तदा सकर्मकात् धातोः कर्मणि उपपदे प्रत्ययः भवति। यदि धातुः अकर्मकः भवति अकर्मकात् धातोः केवल सुबन्ते उपपदे प्रत्ययः भवति इति व्याख्यातं। व्यवस्था तथा कल्पिता। नाम धातोः कृत्प्रत्ययः भवति, उपपदे धातोः कृत्प्रत्ययः भवति। उपपदे धातोः कृत्प्रत्ययः भवति इत्युक्ते यदि सः धातुः सकर्मकः तदा कर्मणि उपपदे धातोः कृत्प्रत्ययः भवति। यदि सः धातुः अकर्मकः सुबन्ते उपपदे धातोः कृत्प्रत्ययः भवति। एवञ्च कर्मणि इति कुत्र भवितव्यं, कर्मणि इति कुत्र न भवितव्यम् इति व्यवस्था कल्पिता पूर्वम्। यदि एवं व्यवस्था क्रियते अत्र कश्चन क्लेशः जातः। कुतः क्लेशः इत्युक्ते स्पृशधातुः सकर्मकः इति कृत्वा पूर्वोक्त नियमानुसारं कर्मणि उपपदे स्पृशधातुः क्विन् भवति इति वक्तव्यं। परन्तु काशिकाकर्तृभिः अत्र किमुक्तं? सुबन्ते उपपदे इत्युक्तं। तथा पूर्वता काशिकाकर्त्रा स्वोक्तस्य नियमस्य भङ्गः कृतः खलु इति प्रश्नः सर्वैः ज्ञातः इति मन्ये। एवं तस्य समाधानाय अत्र प्रतीकं न्यासकर्त्रा उच्यते। पूर्वमेव प्रतिपादितं खलु, अत्र तथा प्रतिपादनरीत्या कर्मणि उपपदे स्पृशधातोः क्विन् भवति इति वक्तव्यं। तथा किमर्थं नोक्तम् इति प्रश्नः। तस्य समाधानं किम्? नैषदोषः कर्तरि इति पूर्वसूत्रावृत्तं वर्तते, तत् कर्तृप्रत्ययार्थं विज्ञायते इति तस्य समाधानं। ननु च सकर्मकत्वात् स्पृशेः कर्मेव उपपदं प्राप्नोति इति प्रश्नः। पूर्वोक्त व्यवस्थाद्वारा कर्मणि उपपदे स्पृशधातोः क्विन् प्रत्ययः भवेत् इत्येव अर्थः भवेत् खलु। तथा अनुक्त्वा सुबन्ते उपपदे स्पृशधातोः क्विन् प्रत्ययः अर्थः भवति। कथं वा उक्तं, किमर्थं वा उक्तम् इति प्रश्नः। नैषदोषः समाधानम्। अयं नाम पूर्वोक्त विचारस्य भङ्गः नास्ति। अयं भङ्गः इति नैव स्वीकर्तव्यं। सः उत्सर्गनियमः। अत्र कश्चन अधिकांशः युक्तः अस्ति। कः अधिकांशः युक्तः अस्ति इत्युक्ते कर्तरि इति पुनः अत्र अस्ति इति कृत्वा नैषदोषः इत्यादिना परिहारः। कथं पुनः कर्तृग्रहणे कर्तुश्च प्रत्ययार्थे विज्ञायमाने सुबन्ते उपपदे प्रत्ययो लभ्यते इत्यर्थः। पुनः कर्तरि इत्यनुवृत्तं, कर्तरि च अनुवृत्तिमात्रेण पूर्वोक्तनियमस्य भङ्गः इति किमर्थं वा स्वीकर्तव्यम् इति पुनः प्रश्नः। तस्य समाधानम् उच्यते। सुबन्तमात्रे उपपदे सति एकः प्रत्ययार्थः कर्ता, कर्मण्युपपदे सति भवति अपरः एकं सुबन्तमात्रे उपपदे सति एकः प्रत्ययार्थः कर्ता, कर्मण्युपपदे सति भवति अपरः करणादौ उपपदे। एवञ्च कर्मण्युपपदे कर्तृभेदः एकः, करणादौ उपपदे कर्तृभेदः अपरः। प्रत्ययार्थः नाम समूहः भेदः वा। इदानीं समूहः कर्तृसमूहः कथं भासते इत्युक्ते कर्मणि उपपदे इति एकः कर्ता, करणादौ उपपदे अन्यः कर्ता इति नाम कर्तृत्वे किञ्चित् भेदः आपादितः। एवं भेदद्वारा तत्र भेदे सति
तत्सम्बन्धभेदेन भिद्यमानस्य कर्तुः प्रत्ययो लभ्यते। कर्तुः यदा भेदः जातः तद्भेदं पुरस्कृत्य तत्र नाम कर्तृत्वे भेदः प्राप्यते। कर्तृत्वभेदम् अङ्गीकृत्य कर्तरि सुबन्ते उपपदे कर्तरि प्रत्ययः, कर्मणि च उपपदे कर्तरि प्रत्ययः इति भेदः लभ्यते। उदाहरणमत्र उच्यते घृतस्पृक् क्विन्प्रत्ययस्य कुः इति गोत्रं गकारे वावसाने इति चर्त्वं ककारः, नकारः क्विन्प्रत्ययस्य कुः इति। क्विन्प्रत्ययस्य कुः इति उच्यमाने क्विपः ग्रहणं स्यात्, अतः नकारः अनुबध्यते। तस्य वारणाय क्विप्रत्ययस्य कुः इति उच्यते तर्हि क्विपः अपि ग्रहणं स्यात्, तस्य वारणाय एवम् उच्यते। प्रकृतेः आर्जुदात्तार्थः नकारः न भवति। स्पृशः एकाच्त्वात् तत्स्वरेणेव सिद्धत्वात्। नाम अत्र स्पृशधातुः इदानीं नकारः निमित्यादेर्नित्यम् इत्यनेन उदात्तस्वरार्थः इति न चिन्तनीयम्। यत्र प्रत्यये नकारः उच्यते तस्य नकारस्य उत्सर्गप्रयोजनं किम् इत्युक्ते निमित्यादिर्नित्यम् इत्यनेन उक्त आदिदात्तः प्रयोजनम्। इदानीं तत् प्रयोजनम् अत्र नास्ति एव, तत्प्रयोजनार्थं नकारः इति न स्वीकर्तव्यम्। यतः अत्र धातुस्वरेण वा प्रत्ययस्वरेण वा स्वरभेदः नास्ति इति कृत्वा तदत्र प्रयोजनं भवितुं नार्हति। अतः नकारस्य प्रयोजनान्तरं वक्तव्यं, तच्च प्रयोजनान्तरम् इदमेव। क्विप्रत्ययस्य कुः इति उच्यते तर्हि क्विपः ग्रहणं स्यात्, तद्बाधनाय क्विप्रत्ययस्य कुः इति वक्तव्यं। क्विप्रत्ययस्य कुः इति वक्तव्यं तर्हि क्विन् इत्यत्र नकारः अपि कर्तव्यः। ककारः गुणप्रच्छेदार्थः, वकारः वेरप्युक्तस्य इति विशेषणार्थः। एतावत्पर्यन्तम् इदं सूत्रं व्याख्यातं न्यासरीत्या। परन्तु अत्र इतोपि विचाराः सम्भवन्ति च। केषां प्रश्नः अस्ति वा? अग्रे पदमञ्जरीं पश्यामः। स्पृशोन्नतकेत्वेन नंश इत्यादि सुपिस्तः इत्यत्र उक्तं सकर्मकेषु कर्मणीति उपतिष्ठते, अन्यत्र सुपि इति। ततश्च सुबन्त्योपपदे क्विन्प्रत्ययः इत्युक्तम् अनुपन्नम् इति भावः। पूर्वोक्तं न्यासवचनमेव अत्र उक्तं। तत् कर्तृप्रत्ययार्थमिति। कर्तरिकृत् इत्येव कर्तरिक्विनः सिद्धत्वात् कर्तरीटनुवृत्तेः नान्यप्रयोजनमस्ति इति भावः। इदमेव प्रयोजनं भवति, कर्तृप्रत्ययार्थमेव अत्र प्रयोगः। नाम कर्तरी इत्यनुवृत्तम्, एतद्विना अन्यत् प्रयोजनम् अनुवृत्तस्य कर्तरी इत्यस्य नास्ति। कर्तृप्रत्ययो लभ्यते इति। कर्मण्युपपदे एकः कर्ता, करणादौ उपपदे च अपरः इत्येवं प्रत्ययो भवति। एतावत्पर्यन्तं सम्पन्नम्। अनन्तरम् उदाहरणेषु गम्यते। घृतस्पृक् इति क्विन्प्रत्ययस्य कुः इति शकारस्य शकारः, क्विन्प्रत्ययस्य कुः किञ्चित् प्रक्रियायां गम्यते। घृतस्पृश् इति क्विबन्तं नाम कृदन्तं प्रातिपदिकं लब्धम्। इदानीं घृतस्पृश् इत्यत्र कृदन्तं प्रातिपदिकस्य क्विन्प्रत्ययस्य कुः इत्यनेन नाम घृतस्पृश् इति प्रातिपदिकं, तस्य प्रथमवचने सुप्रत्ययः, तस्य हल्ङ्यादिना लोपः। घृतस्पृश् इति इदानीं पदं जातं, घृतस्पृश् इत्येव पदं, परन्तु इदं प्रयोगार्थं नास्ति। नित्यकार्याणां बहूनां प्रवृत्तिसम्भवात् पदमात्र नाम ज्ञानं यत्र अस्ति, इदं पदम् इति ज्ञातं चेदपि तत् प्रयोगार्थं न भवति। यतः तद् परिनिष्ठितं नास्ति। परिनिष्ठितम् इति किञ्चित् अस्माभिः इदं सर्वं संस्कृतभाषायामेव उच्यते, वक्तुं च शक्यते। भाषां तद् एवं वक्तुमेव न, पदमिति कल्पनमेव न सम्भवति। किं नाम पदम् इत्युच्यते तर्हि भाषान्तरेषु कथं वा उच्यते, तद् वक्तुमेव न शक्यते। तद् इदानीं घृतस्पृश् इति पदं जातं। घृतस्पृश् इति नाम कृदन्तं प्रातिपदिकं, तस्मात् प्रथमवचने सुप्रत्ययः, तस्य हल्ङ्यादिना लोपः। इदानीं घृतस्पृश् इति प्रत्ययलक्षणमिति आश्रित्य इदं घृतस्पृश् इति पदं जातं। घृतस्पृश् इति पदं
परन्तु इदं प्रयोगार्थं वा इत्युक्ते प्रयोगार्थं न भवति। यद्यपि नापदं प्रयुञ्जीत इति निषेधः, पदमेव प्रयुञ्जीत अपदं न प्रयुञ्जीत इति नियमः। इदं पदं घृतस्पृश् इति पदं यद्यपि इदं पदं तथापि इदं प्रयोगार्थं न भवति। किमर्थं प्रयोगार्थं न भवति इत्युक्ते इदं परिनिष्ठितं नास्ति। परिनिष्ठितमिति अस्माकं व्याकरणे उक्त अन्यः अनन्यसाधारणः विलक्षणः कश्चन विचारः। परिनिष्ठितं नाम किम् इत्युक्ते अष्टाध्याय्यां यानि नित्यशास्त्राणि उक्तानि तेषां नित्यशास्त्राणां प्रवृत्ति नाम प्रवृत्त्यसम्भवः। अष्टाध्याय्यां यानि वा नित्यशास्त्राणि तत् सर्वमपि तेषु सर्वं यत्किञ्चिदपि शास्त्रम् इदानीमत्र प्रवर्तितुं सम्भव एव नास्ति इति या स्थितिः सा स्थितिः परिनिष्ठितस्थितिः इत्युच्यते। इदानीं यदा सर्वाणि नित्यशास्त्राणि प्रवृत्तानि इदानीं कस्यापि नित्यशास्त्रस्य प्रवृत्तेः अवकाशः नास्ति इति स्थितिः भवति, तादृशमेव प्रयोक्तव्यम्। इदानीं घृतस्पृश् इति पदं यद्यपि जातं परन्तु अत्र नाम अष्टाध्याय्याम् उक्तेषु नित्यशास्त्रेषु बहूनां प्रवृत्त्यवकाशः अस्ति, अतः इदमत्र न प्रयोक्तव्यम्। कानि तानि नित्यशास्त्राणि इति वक्तुम् अत्र पदमञ्जरीकर्तृकी किञ्चित् योज्यते। घृतस्पृश् इति प्रातिपदिकं तत्र चकारस्य किञ्चित् कुहु इत्यनेन पूर्वं नाम घृतस्पृश् इत्यत्र शकारस्य कः कवर्गीयवर्णः भवति इत्युक्ते शकारः भवति, मूर्धन्यशकारः। तस्य कारणमुच्यते। शकारस्य शकारः सोष्णत्वेन आन्तर्गम्यः। घृतस्पृश् इत्यत्र शकारः अस्ति, अयम् ऊष्मा शशसः ऊष्मानः इत्युच्यते, अतः अयं शकारः ऊष्मा भवति। एवम् ऊष्मणः शकारस्य स्थाने ऊष्मा शकारः एव भवति। ऊष्मा शकारः भवति तर्हि किं जातं घृतस्पृश् इति मूर्धन्यासम् इदं जातम्। इदानीं झलान् जशोन्ते इत्यनेन जष्टुम् इतोपि महती प्रक्रिया अस्ति। अत्र सा सर्वा प्रक्रिया पदमञ्जर्यामपि नोच्यते। सिद्धान्तकौमुद्यां सुबन्तशब्दाधिकारे द्रष्टव्यम्। झलान् यशोन्ते क्विनः ककारः गुणवृत्तिप्रच्छेदार्थः इकारः वेर् अपृक्तस्य इति विशेषणार्थः नकारः किमर्थः एकाभ्यां वयं विधीयते तत्र धातुस्वरेणेव सिद्धम्। एवम् काशिकायाः विचारे इदं नास्त्येव, न्यासेपि इदं न स्पृष्टं, पदमञ्जर्यां योच्यते। नकारः किमर्थः क्विन् इत्यत्र नकारः किमर्थः इत्युक्ते अयं स्वरार्थः इति वक्तुं न शक्यते इति वक्तुं भूमिका आरच्यते। एकाच्भ्यः अयं विधीयते, पिन् प्रत्ययः स्पृशधातोः विधीयते, स्पृशधातुश्च एकाच् भवति, एकाच् भवति इति कृत्वा धातुस्वरेणेव नाम एकः स्वरः। निमित्यादेर्नित्यनित्यनेन यत्र नित् प्रत्ययः भवति तत्र प्रकृतेः आदिदात्तस्वरो भवति इति सूत्रार्थः। इदानीं धातोः इति सूत्रेण धातोः आन्तोदात्तः उच्यते। नित् प्रत्ययः भवति तर्हि पूर्वोक्त धातोः आदिदात्तस्वरः भवति इत्यस्य यावानर्थः, धातोः अन्तोदात्तः भवति इत्यस्य यावानर्थः प्रकृते स्पृशधातोः धातुस्वरेण स्पृश् इत्यत्र ऋकारः उदात्तो भवति इति उच्यते वा, अथवा नित् प्रत्ययपदे आद्यस्य अधः ऋकारस्य उदात्तो भवति इति उच्यते वा, एक एव अर्थः, तत्र भेदो नास्ति। धातोः एकाच् यत्र अनेकाच् धातवः सन्ति तत्र धातुस्वरेण अन्तोदात्तत्वं भवति, प्रत्ययस्वरेण आदिदात्तत्वं भवति इति पुनः भेदः भवति। इदानीं वयं धातुः स्पृशधातुः एकाच् इति कृत्वा धातुस्वरेण वा प्रत्ययस्वरेण वा नाम प्रत्ययस्वरेण वा इत्युक्ते प्रत्ययमाश्रित्य प्रवृत्तिस्वरेण वा ऋकारस्यैव स्वरः सिद्ध्यति इति कृत्वा नित्स्वरार्थः अयं नकारः इति वक्तुं न शक्यते। एकाच्भ्यः अयं विधीयते तत्र धातुस्वरेणेव सिद्धम्। यस्तर्हि अनेकाच् यत्र अनेकाच् अस्ति तर्हि तत्र का गतिः इति पुनः अनेकाच् विषये उच्यते।
दधृत् इति अनेकार्थ धातुः दधृत् इति अनेकार्थ अस्ति खलु तत्र का गतिः इत्युक्ते दधृत् यत्र यस्य इति अनेकार्थ दधृत् इति वक्ष्यते तत् दृशेः द्विर्वचनम् अन्तोदात्तत्वं चेति धातुविषये पुनः तत्र वार्तिकान्तरम् उच्यते अतः अनेकार्थधातुविषये वारणार्थं नकारः इत्यपि नापेक्षितम् एवं तर्हि तत् समाधानम् अन्तिमसमाधानम् इदमेव क्विन्प्रत्ययस्य कुः इति विशेषणार्थः क्विप्रत्ययस्य इति उच्यमाने सन्देहः स्यात् क्वेः वा क्विपः वा निर्देशः क्वेरपि निर्देशे पकारः अनित्यायत्वेन द्विर्वचनम् किन्तु अत्र अन्या कोटिः क्विप्रत्ययस्य कुः इति उच्यते तर्हि इदानीं क्विप् इति पकारान्तप्रत्ययः अयं नास्ति क्विप्रत्ययः स्पृशोऽन्धके क्विः इत्येव सूत्रम् इदानीं स्पृशोऽन्धके क्विः इत्येव सूत्रं स्वीक्रियते चेदपि क्विन् प्रत्ययस्य कुः इति सूत्ररचनवेलायां क्विप्रत्ययस्य इत्यत्र नाम क्वि इत्यनन्तरं पकारः अस्ति तस्य पकारस्य अन्त्यजा इत्यनेन द्वित्वं भवत्येव द्वित्वं भवति तर्हि तत्रापि पकारद्वयं क्विप् प्रत्ययस्य कुः इत्येव वक्तव्यम् क्विप् प्रत्ययस्य कुः इति उच्यते तर्हि तत्रापि पुनः वकारः अयं प्रत्ययसम्बन्धी वा धातुसम्बन्धी वा अथवा द्वित्वद्वारा लब्धः वा इति पुनः शङ्का धातुसम्बन्धी न लभ्यते प्रत्ययसम्बन्धी पकारः वा अयम् अथवा द्वित्वद्वारा लब्धः वा इति सन्देहः एवंविधसन्देहाः नैव भवेयुः इति कृत्वा सूत्रकारेण क्विन् प्रत्ययस्य कुः इति उक्तम् अतः तदर्थम् अत्रापि स्पृशोऽन्धके क्विन् इत्यत्र नकारः कर्तव्यः एव इति अत्र पूरितं सम्पूर्णतया अत्रापि न साधितम् एतावत्पर्यन्तं सर्वेषां स्पष्टं वा अहं किञ्चित् वेगेन गच्छामि एवम् एवं केषां प्रश्नः अस्ति तर्हि पृच्छन्तु यदि प्रश्नः भवति चेदेव मया ज्ञायते भवद्भिः अवगम्यते वा न वा एवम् एवम् अस्तु यतः इमे विचाराः एकवारं श्रवणेन वा स्मरणेन वा बुद्धौ न प्रविशन्ति बहुवारं पठ्यन्ते चेदपि क्वचित् ज्ञायन्ते क्वचित् न ज्ञायन्ते क्वचित् स्मर्यन्ते क्वचित् न स्मर्यन्ते अत्यन्तं कठिनं भवति शास्त्रम् इत्युक्ते एवं कष्टं शास्त्रम् इति सर्वैः उच्यते केषां प्रश्नः अस्ति तर्हि प्रष्टुं शक्यते अन्यथा वयम् अग्रिमकक्षायाम् अन्यत्र ग्रन्थेषु किम् उक्तमिति कौमुद्यादिग्रन्थान् स्वीकृत्य पश्यामः एतावत्पर्यन्तं काष्कारीत्या अत्र नकारः नापेक्षितः कर्तरी इत्यनुवर्तनीयम् एवञ्च कर्तरी इति अनुवृत्तं तर्हि कर्मणि उपपदे धातुः क्रिञ्प्रत्ययः भवति सुष्ठुधातुः क्रिञ्प्रत्ययः भवति एवं करणादौ सुबन्ते उपपदे च स्पृशधातुः क्रिञ्प्रत्ययः भवति इति अर्थद्वयं लब्धं तेन घृतं स्पृशति इत्यर्थे घृतस्पृक् इति लब्धम् एवञ्च मन्त्रेण स्पृशति जलेन स्पृशति इत्यादिषु मन्त्रस्पृक् जलस्पृक् इत्यादि रूपाणि सिद्धानि कर्तरी इत्यनुवर्तनीयमेव नकारः नापेक्षितः नकारः नापेक्षितः इति परमसिद्धान्तसमाधानं नकारः क्विन्प्रत्ययस्य कुः इत्यत्र अस्यैव ग्रहणार्थः इति काशिकारीत्या समाधानम् अन्यत्र ग्रन्थेषु कथं व्याख्यातं किं वा अधिकतया विचारयन्ति अग्रिमकक्षासु द्रक्ष्यामः केषां प्रश्नः अस्ति वा Yes. अस्तु तर्हि वयम् अग्रिमकक्षायां मेलिष्यामः प्रायः अग्रिमकक्षा शुक्रवासरे एव भविता तत्र परिवर्तनं न स्यात् यदि स्यात् तर्हि सूचयामि नमो नमः అప్పుడైతే కాట పట్టిన రాబోనా గంట అయింది కదా తల్లి
నా తిండి గంట పట్టిందా? నీ భోజనమే గంట పట్టలేదు, నీ భోజనం 10 నిమిషాలు అయిపోయింది, కడుక్కోవడానికి గంట పట్టింది. ఏం లేదు. అటుకులు వేసుకొని అవన్నీ వేసుకొని తిన్నా. మజ్జిగ వేసుకొని లేచి మజ్జిగ దాహం వేసుకుని అద్దాకి వెళ్ళని మజ్జిగ వేసుకుని తిన్నాను. ఏం చేస్తా? ఆ గిన్నెలో కాలుగిలో మజ్జిగ ఉంచి నాకు వేసుకుని పోతుంది లోటాలది. నేనే చిన్న బయట పెట్టి నేను లోటాల మధ్య ఫ్రిడ్జ్ని పెట్టాలి వేసుకున్నా. ఇక పెరుగు కూడా ఉంది వేసుకుంటుంది. ఎవరు తలుపులు తీయట్లేదు, చలి తలుపులు వేసి కూర్చున్నా అందరి ఇంట్లో. చలి కూర ఉంచారు. మజ్జిగ తినేసినా మర్చిపోక మజ్జిగ వేసుకో. నేను అదే వేసుకున్నా. చిన్న మేము మజ్జిగ వేసుకో. మరి మర్చిపోతాం మామూలు వేసుకున్నాం మజ్జిగ వండుకోవాలి. వచ్చేసి